श्रीरङ्गनाथपादुकासहस्रं पद्धति 4 समर्पणपद्धति अनिष्टु भजामः पादुकेयाभ्यां भरतस्याग्रजस्तदा प्रायः प्रतिप्रयाणाय प्रास्थानिकमकल्पयत् वसन्ततिलकम् राज्यं विहाय रघुवंशमहीपतीनां पौरांश्च पादरसिकान् पृथिवीं च रक्तां त्वामेव हन्तचरणावनि सम्प्रयास्यन् आलम्बदप्रथममुत्तरकोसलेन्द्रः प्राप्ते प्रयाणसमये मणिपादरक्षे पौरानवेक्ष्य भवती करुणप्रलापान् मञ्जुप्रणादमुखरा विनिवर्तनार्थं रामं पदग्रहणपूर्वमयाचतेव मत्वा तृणाय भरतो मणिपादरक्षे रामेण तां विरहितां रघुराजधानीं त्वामेव सप्रणयमुज्जयिनीमवन्दीं मेने महोदयमयीं मधुरामयोध्यां रामात्मनः प्रतिपदं मणिपादरक्षे विश्वम्भरस्य वहनेन परीक्षितां त्वां विश्वस्य देवि वहने विनिवेशयिष्यन् विश्रब्ध एवं भरतो भवतीं ययाचे भक्त्या परं भवतु तद्भरतस्य साधोस्त्वत्प्रार्थनं रघुपदौ मणिपादरक्षे केनाशयेन स मुनिः परमार्थदर्शी भद्राय देवि जगदां भवतीमवादीत् रामे वनं व्रजति पङ्क्तिरथे प्रसुप्ते राज्यापवादचकिते भरते तदानीम् आश्वासयेत्क इव कोसलवासिनस्तान् सीदेव चेत्त्वमपि साहसवृत्तिरासीः पादावनिप्रभवतो जगदां त्रयाणां रामादपि त्वमधिका नियतं प्रभावाद नो चेत् कथन्नु भरतस्य तमेव लिप्सोः प्रत्यायनं परिपणं भवती भवित्री मन्ये नियुज्य भवतीं मणिपादरक्षे पार्ष्णिग्रहस्य भरतस्य निवर्तनार्थं रत्नाकरं सपदि गोष्पदयन् विजिज्ञे रामः क्षणेन रजनीचरराजधानीम् पादावनिप्रभुतरानपराधवर्गान् सोढुं क्षमा त्वमसि मूर्तिमदीक्षमैव यत्त्वां विहाय निहताः परिपन्थिनस्ते देवेन दाशरथिना दशकण्ठमुख्याः वाक्ये गरीयसि पितुर्विहितेऽप्यतृप्त्या माधुर्मनोरथमशेषमवन्ध्ययिष्यन् मन्ये तदा लघुपतिर्भरतस्य तेने मादस्त्वयैव मणिमौलिनि वेशलक्ष्मीम् पादाम्बुजाद्विगलितां परमस्य पुंसस्त्वामादरेण विनिवेश्य जडाकलापे अङ्गीचकारभरतो मणिपादरक्षे गङ्गाधिरूढशिरसो गिरिशस्य कान्तिम्
अविकलमधिकर्तुं रक्षणे सप्तलोक्या रघुपतिचरणेनन्यस्तदिव्यानुभावम् अभजदभरतस्त्वामञ्जसा पादरक्षे मणिमकुटनिवेशत्यागधन्येन मूर्ध्ना इयमविकलयोगक्षेमसिद्ध्यै प्रजानामलमिति भरतेन प्रार्थितामादरेण रघुपतिरधिरोहन्नभ्यषिञ्चत् स्वयं त्वां चरणनखमणीनां चन्द्रिका निर्झरेण प्रणयिनि पदपद्मे गाढमाश्लिष्यति त्वां विधिसुधकथितं तद्वैभवं ते विदन्तः अनुदिनमृषयस्त्वामर्चयन्त्यग्न्यगारे रघुपतिपदरक्षे रामगिर्याश्रमस्थाः नियतमधिरुरोहत्वामनाधेयशक्रिं निजचरणसरोजे शक्रिमाधातुकामः स कथमितरथा त्वां न्यस्य रामो विजह्रे दृशदुपचितभूमौ दण्डकारण्यभागे रघुपतिपदपद्माद्रत्नपीठे निवेष्टुं भरतशिरसि लग्नां प्रेक्ष्य पादावनि त्वां परिणतपुरुषार्थः पौरवर्गस्वयं ते विधिमभजत सर्वो वन्दिवैतालिकानाम् उपजाति अनन्यराजन्यनिदेशनिष्ठां चकारपृथ्वीं चतुरर्णवान्तां भ्रातुर्यियासोर्भरतस्तदा त्वां मूर्ध्ना वहन्मूर्तिमदीमिवाज्ञाम् शार्दूलविक्रीडितम् यद्भ्रात्रे भरताय रङ्गपतिना रामत्वमातस्थुषा नित्योपास्यनिजाङ्घ्रिनिष्क्रयतया निश्चित्य विश्राणितं योगक्षेमवहं समस्तजगदां यद्गीयते योगिभिः पादत्राणमिदं मिदम्पचकथा मग्नाय मे निह्नुताम् गीति भरतस्येव ममापि प्रशमितविश्वापवाददुर्जाता शेषेव शिरसि नित्यं विहरदुरघुवीरपादुके भवति इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे समर्पणपद्धतिश्चतुर्थी। ॐ